अथ द्वाविंशोऽध्यायः। मिथुनराशेः मृगशिरा नक्षत्रस्य तृतीयचरणम्। शिव उवाच नर्मदा दक्षिणे तीरे पुरीका नाम वै पुरी, तस्यां पुर्यां विशालाक्षी कुलालो धनवानपि। कुलालकर्मतो देवी बहुद्रव्यमुपार्जितम्, कर्मचन्द्र इति ख्यातः तस्य पत्नी च देवकी। स्वकर्मनिरतो नित्यम् पात्रं कृत्वा दिने दिने, एवं सर्वं वयो जातं वृद्धत्वं च ततोऽभवत्। वृद्धे जाते महादेवी दरिद्रत्वमजायत। शूर्पकारस्य वै द्रव्यं व्यवहारे गृहीतवान्, 100 संख्यामितं स्वर्णं व्ययं सर्वं कृतं शिवे। कुलालस्य भवेन् मृत्युः, पत्नी तस्य मृता पुरा। नर्मदाया महादेवी तावुभौ मृत्युरापतुः। तत्तीर्थस्य फलात् देवी स्वर्गलोकं गतावुभौ। बहुवर्षसहस्राणि ताभ्यां भुक्तं शुभं फलम्। ततः पुण्यक्षये जाते मृत्युलोके च जायते। मानुषेऽपि शुभं जन्म धनधान्यसमन्वितः। पुनर्विवाहिता नारी पूर्वजन्म प्रसङ्गतः, ऋणसम्बन्धतो देवी पुत्रो जातस्तदा शिवे। शूर्पकारो महादेवी वैरुध्यं बालतः कृतं, प्रत्यहं वसु यल्लब्धं तत्सर्वं च व्ययं तथा। द्यूतवेश्या प्रदानेन धनं सर्वं व्ययं गतम्। युवा जातो यदा देवी पुत्रः कन्या समन्वितः, मरणं तस्य वै जातं पुनः पुत्रो न जायते। अथ शान्तिं प्रवक्ष्यामि शृणु सर्वं वराणने। गायत्री लक्षजाप्येन त्रयम्बकेन तथा प्रिये। कर्तव्यं कुण्डमुग्रं वै त्रिकोणं विधिवत् प्रिये। होमं च कारये देवी दशांशं तर्पणं ततः। ततो वै कपिलां दद्यात् हेमशृङ्गी महाम्बराम्। एवं कृत्वा वरारोहे पुनः पुत्रः प्रजायते। शूर्पकारस्य प्रतिमां फलं 17 तु सुवर्णस्यैव भो देवी रचितां वस्त्रच्छादितां। शूर्पं रौप्यस्य वै कुर्यात् फलषष्ठी प्रमाणतः। प्रदद्याद्वेदविदुषे ब्राह्मणाय सुतेजसः, तस्योदेशेन भो देवी ऋणबन्धात् प्रमुच्यते। पुत्रश्च जायते देवी नात्र कार्या विचारणा। इति 22ोऽध्यायः।